अधिकं पृथुलाकार आधेयादिक्यवर्णनम् ब्रह्माण्डानि जले यत्र तत्र मान्ति न ते गुणाः अधिकालङ्कारः इत्युच्यते। अधिकालङ्कारः कुत्र भवति इति चेत् अतिपृथुत्वेन प्रसिद्धात् आधारात् आधेयस्य आधिक्यवर्णनम् अधिकम्। सर्वत्रापि आधेयः यः भवति सः न्यूनः भवति, अधिकरणं यद्भवति तदधिकं भवति। परन्तु यत्र सुन्दररूपेण अधिकरणाद् अपि आधेयस्य आधिक्यस्य वर्णनं क्रियते तत्र अधिकालङ्कारः इति उच्यते। आधेयो नाम कः? यस्मिन् वस्तुनि यत् भवति सः आधेयः। अर्थात् अस्माकं तर्कशास्त्रे एवमुच्यते सुलभरूपेण, गन्धः पृथिव्यां वर्तते, गन्धः पृथिव्याम्, अतः गन्धवती पृथिवी इति पृथिव्याः लक्षणं। गन्धः पृथिव्यां वर्तते चेत् आधेयः गन्धः इति उच्यते। यः वर्तते सः आधेयो भवति, यत्र वर्तते तत् अधिकरणं भवति। एवञ्च गन्धः पृथिव्यां वर्तते इति यद्युच्यते तर्हि आधेयः गन्धः भवति, अधिकरणं पृथिवी भवति। अतः एवञ्च यत् सर्वत्रापि किं भवति, अधिकरणं पृथु भवति, आधेयः लघु भवति। परन्तु अत्र पुनः यत्र पुनः आधेयस्य अधिकरणादपि आधिक्यम् उपवर्ण्यते तत्र अधिकालङ्कारः, परन्तु तत् सुन्दरं भवेत्। अतः अत्र उच्यते ब्रह्माण्डानि जले यत्र न ते तत्र मान्ति न ते गुणाः इति उक्तम्। राजानम् उद्दिश्य एवम् उच्यते, हे राजन्, तव गुणाः अत्यधिकाः सन्ति। यस्मिन् जले ब्रह्माण्डानि मज्जितानि वर्तन्ते तस्मिन् जले तव गुणाः न मान्ति, तत्र राज्ञः गुणाः न मान्ति, तत्र अन्तर्हिताः न भवन्ति, अर्थात् आधिक्यात्। अतः तव गुणाः जलादपि अत्यधिकाः तव गुणाः सन्ति, अतः अत्र अधिकालङ्कारः इत्युच्यते। ब्रह्माण्डानामपि आधारत्वात् अतिविस्तीर्णं भवति जलम्, एवञ्च तादृश अतिविस्तीर्णे जलेपि राज्ञः गुणाः न मान्ति, न तत्र भवन्ति इति आधेयभूतानां गुणानाम् आधिक्यवर्णनात् अधिकालङ्कारः इत्युच्यते। Where the contents is mentioned to be larger than the container, the one who takes the other objects, that is container. So the container which is reputed to be large, the figure is adhikalankara. Example, your virtues are not contained in the waters, where many worlds, many brahmandas have been contained. No, this is the example. Here the virtues are said to be larger than the large container. So that is the waters of deluge. So atra adhikalankarah. अपरम उदाहरणं वर्तते, युगान्तकालप्रतितं मृदात्मनः जगन्ति यस्यां सविकासमासत तनोमुस्तत्र न कैटभद्विजः तपोधनाभ्यागमतं भवामुदः इति वर्तते। अयं श्लोकः कुत्र वर्तते? अयं श्लोकः शिशुपालवदे वर्तते। यदा नारदः
पाण्डवानां भवनं प्रति आगतवान्। श्रीकृष्णः तत्र आसीत्। श्रीकृष्णस्य भवनं प्रति यदा नारदः आगतवान् तदानीं नारदम् उद्दिश्य एवमुच्यते, तपोदना अभ्यागमसम्भवामुदः। पतो तपोधनस्य नारदस्य आगमनेन यश्च सन्तोषः समजनि, तादृशसन्तोषः सन्तोषं धारयितुं धारयितुं श्रीकृष्णस्य उदरे स्थलावकाशः नासीत्। अर्थात् तादृश अत्यधिकसन्तोषः समुत्पन्नः। अतः भगवतः श्रीकृष्णस्य उदरे तस्य अवकाशः अल्पः सञ्जातः, न पर्याप्तः अवकाशः तत्र भवेत्, तत्र न अभूत् इति उच्यते। परन्तु श्रीकृष्णस्य उदरं कीदृशं? श्रीकृष्णस्य उदरं पुनः युगान्तकालप्रतिसंहृतात्मनः जगन्ति यस्यां सविकासमासत। यस्यां तनौ अर्थात् यस्य श्रीकृष्णस्य शरीरे अर्थात् उदरे एव यदा ब्रह्माण्डस्य लयः भवति तदानीं सर्वे जीवाः, सर्वे पदार्थाः, सर्वेपि लोकाः कुत्र भवन्ति? श्रीकृष्णस्य उदरे प्रलयकाले भवन्ति। एवञ्च समग्रब्रह्माण्डस्य अधिकरणभूतं श्रीकृष्णस्य उदरं। तादृश अत्यधिकं विस्तृतं वर्तते श्रीकृष्णस्य उदरं। तत्र ब्रह्माण्डानि वर्तन्ते। परन्तु इदानीं नारदस्य आगमनेन यश्च सन्तोषः प्रादुर्भूतः स तु सन्तोषस्य, तादृशसन्तोषस्य अवकाशः नाभूत्। अर्थात् तस्य उदरं यत् विस्तीर्णमासीत् ततोप्यधिकरूपेण सन्तोषः समजनि इति वर्णनं कृतम्। अतः सन्तोषस्य तत्र आधातुं, तत्र स्वीकर्तुं, तत्र स्थापयितुं श्रीकृष्णस्य स्थलावकाशः न अभूत् इति अत्र वर्णनं कृतम्। अतः अत्र अधिकालङ्कारः। हरये नमः। द्वितीयम् अधिकालङ्कारः। द्वितीयाधिकालङ्कारः पृत्वाधेयात् यदाधाराधिक्यं तदपि तन्मतं कियद् वाग्ब्रह्म यत्र एते विश्राम्यन्ति गुणास्तव इति उच्यते। अत्र अर्थात् पृथुत्वेन प्रसिद्धात् आदेयात् आधारस्य आधिक्यवर्णनं द्वितीयम् अधिकम्। इदानीं श्रीरामचन्द्रं प्रति एतद् उच्यते। पृथुत्वेन प्रसिद्धात् आदेयात्। यद्यपि आदेयः यः वर्तते सः अत्यन्तं पृथुत्वेन प्रसिद्धो वर्तते। आधारः यः वर्तते सः लघुत्वेन प्रसिद्धः वर्तते। परन्तु एवञ्च यत्र पुनः पृथुत्वेन प्रसिद्धस्यापि प्रसिद्धात् आदेयादपि आधारस्य यदि आधिक्यं वर्णनं क्रियते तर्हि द्वितीय अधिकालङ्कारः भवति। सर्वत्रापि आधारस्य आधिक्यम् आवश्यकमेव, परन्तु यत्र पुनः आदेयस्य पृथुत्वं प्रसिद्धं वर्तते तत्रापि तत् स्वीकृत्य यदि आधारस्य आधिक्यम् उपवर्ण्यते तर्हि द्वितीयः अधिकालङ्कारः। हे राम, तव अनन्तकल्याणगुणाः यत्र विश्राम्यन्ति असम्पादं तिष्ठन्ति तत् वाग्ब्रह्म शब्दब्रह्म कियत् किं परिमाणं स्यात्? तत् परिमाणम् एतावत् इति निर्णेतुं न शक्यते इति उक्तम्। अत्र आदेयगुणापेक्षया आधारस्य शब्दब्रह्मणः आधिक्यम् उक्तम्, स्पष्टं वर्तते अत्र। एवञ्च गुणाः अनन्तकल्याणगुणाः श्रीरामचन्द्रे वर्तन्ते।
एवञ्च गुणाः यत्र विश्राम्यन्ति बाधेन विना विना बाधं यत्र तिष्ठन्ति श्रीरामचन्द्रे तत्र तद्वाग्ब्रह्म शब्दब्रह्म कियत् किं परिमाणं स्यात् इति तत्परिमाणम् एतावतिति निर्णेतुं न शक्यते इति उक्तम्। एवञ्च अधिकरणं किं शब्दब्रह्म शब्दब्रह्म कियत् इति कथनेन आधिक्यम् अत्र उपवर्णितम्। एवञ्च पृथुत्वेन प्रसिद्धः वर्तते अनन्तकल्याणगुणसमुदायः तस्मादपि शब्दब्रह्म अधिकं वर्तते इति अत्र उपवर्णनात् द्वितीय आधिक्यालङ्कारः where the container is described to be larger than the large contents. It is the second variety of adhikalankara. Everywhere the container should be larger than the container. But here, how large is the all-pervading God of speech, where your innumerable virtues rest. So this is the example. Because these virtues, that innumerable iti katanat, atra adhikyam pruthutvam prasiddham bhavati. Aparam udaharanam evam vartate. Aho vishalam bhupala bhuvanat tritayodaram mati matum ashakyopi yasho rashir yadatrate iti uttam. Aho vishalam bhupala राजानम् उद्दिश्य उच्यते हे भूपाल भुवनत्रितयोदरम् अहो विशालम् भुवनत्रितय उदरं विशालम् हे भूपाल तव माति मातुम् अशक्योपि यशोराशिः यदत्रते तव यशोराशिः यः वर्तते सः यशोराशिः मातुम् अशक्यः अर्थात यत् परिमाणं वर्तते इति गणयितुं न शक्यो वर्तते तव यशोराशिः अर्थात अनंत परिमाणं वर्तते तव यशोराशिः यदत्र यदत्र ते माति तव समीपे तादृश यशोराशिः वर्तते इदानीम् इति आधेयभूतस्य यशोराशेः पृथुत्वेन प्रसिद्धस्यापि अर्थात् अगणित यशोराशिः इति कथनात् अगणितत्वं यशोराशौ उक्तम् अतः पृथुत्वेन प्रसिद्धस्यापि यशोराशेः तव समीपे सः यशोराशिः वर्तते इति कथनात् एवञ्च आधारस्य भुवनत्रितयोदरं तस्य विशालत्वस्य कथनात् अत्र अधिकालङ्कारः एवञ्च अधिकालङ्कारे द्वैविध्यं प्रथमाधिकालङ्कारः यत्र आधेयस्य आधिक्यं वर्णनं क्रियते तत्र एकः अधिकालङ्कारः यत्र पृथुत्वेन प्रसिद्धस्यापि आदेयस्य तस्मादपि यदि आधारस्य आधिक्यम् उपवर्ण्यते तर्हि द्वितीय अधिकालङ्कारः इति अत्र सुस्पष्टम् उक्तम्। अतः अस्माभिः किमुच्यते हरे नमः इति उच्यते। श्रीकृष्णार्पणमस्तु।